श्री गुरुभ्यो नमः। मध्वादिष्वसंभवादनधिकारं जैमिनि। पूर्वपक्ष सूत्रम पुनः पूर्वपक्ष क्रियते। इह देवादीनामपि ब्रह्मविद्यायामस्त्यधिकारः इति यत् प्रतिज्ञातं तत् पर्यावर्त्यते तत्पर्यावर्त्यते निराक्रियते। देवादीनाम् अनधिकारं जैमिनिराचार्यो मन्यते। जैमिनिराचार्यः देवानाम् अनधिकारं मन्यते देवादीनां। कस्मात्? मध्वादिष्व असम्भवात्। ब्रह्मविद्यायाम् अधिकाराभ्युपगमैः विद्यात्वाविशेषान् मध्वादिविद्यास्वप्यधिकारोऽभ्युपगम्येत न चैवं सम्भवति। कथम्? मधुविद्या इति काचन उपासना। तत्र आदित्यः उपास्यो वर्तते। एवमेव यद्यद्देवताकम् उपासनं नाम देवतासम्बन्धीनि उपासनानि वर्तन्ते अनेकानि। तेषु उपासनेषु तस्याः देवतायाः अधिकारो न वक्तुं शक्यते। यदि ब्रह्मविद्यायाम् अधिकारः अभ्युपगम्यते तर्हि ब्रह्मविद्यायाः औपनिषदत्वाविशेषेण तत्र विहितासु उपासनास्वपि अधिकारः स्यादिति आपत्तिः दीयते। न चैवं सम्भवति। कथम्? असौ वा आदित्यो देवमधु इत्यत्र मनुष्या आदित्यं मध्वध्यासेन उपासीरन्। मनुष्याः आदित्यम् उपासीरन्। कथं? मध्वध्यासेन मधुत्वम् आदित्ये प्रकल्प्य। इदमेकम् उपासनं तत्र छान्दोग्ये विहितं वर्तते। आदित्यस्य उपासनं मधुत्वेन प्रकल्पनं कृत्वा। देवादिषु ह्युपासकेषु अभ्युपगम्यमानेषु आदित्यः कम् अन्यमादित्यम् उपासीत। आदित्यः यदि आदित्योऽपि कश्चित् देवः तस्यापि यदि उपासने अधिकारः स्यात् तर्हि सः कम् अन्यम् उपासीत? पुनश्च आदित्यव्युपाश्रयाणि पञ्चरोहितादीन्यमृतान्युपक्रम्य वसवो रुद्रा आदित्या मरुतः साध्याश्च पञ्चदेवगणाः क्रमेण तत्तदमृतमुपजीवन्तीत्युपदिश्य स य एतदेवममृतं वेद वसूनामेवैको भूत्वा अग्निनैव मुखेन एतदेव अमृतं दृष्ट्वा तृप्यति इत्यादिना वस्वाद्युपजीव्यान्यमृतानि विजानतां वस्वादिमहिमप्राप्तिं दर्शयति। वस्वादिस्वरूपप्राप्तिं दर्शयति इति। तत्रैव तस्यैव उपासनस्य अन्ये केचन विशेषाः। आदित्यव्यपाश्रयाणि रोहितादीनि रूपाणि। रोहितादीनि आदित्यस्य रोहितं रूपमस्ति तदिदमेव, कृष्णं रूपमस्ति तदिदमेव इत्यादीनि आदित्यसम्बन्धीनि कानिचित् रूपाणि उदाहृत्य रोहितादीनि अमृतानि उपक्रम्य, अमृतम् इति तत्र संज्ञापि दत्ता वर्तते, उपक्रम्य वसवो रुद्राः आदित्याः मरुतः साध्याश्च पञ्चदेवगणाः क्रमेण तत्तदमृतम् उपजीवन्ति। एते देवाः आदित्यसम्बन्धीनि रोहितादीनि उपजीवन्ति। रोहितादीनि नाम तत्रत्य रूपविशेषः, तत्र रूपविशेषः परिकल्पनमेव। तत्र एतद्भवति एतद्भवति इत्यादि उपासनासम्बन्धिविशेषः। अस्माकम् इदानीं तत्सर्वं नापेक्षते, किमपि भवतु। अत्र उक्तमस्ति वसवो रुद्राः आदित्याः एते देवगणाः अमृतम् उपजीवन्ति इत्युपदिश्य स य एतदेवम् अमृतं वेद। एते देवाः अपि इदमेव अमृतम् उपजीवन्ति, आदित्यसम्बन्धि इदम् उपजीवन्ति इत्युक्त्वा उपासनं विधत्ते। स य एतदेवम् अमृतं वेद वसूनाम् एव एको भूत्वा, इदम् अमृतत्वेन यः उपास्ते सः वसूनाम् एको भूत्वा अग्निनैव मुखेन एतदेव अमृतं दृष्ट्वा तृप्यति। स्वयं वसुः वस्वादिरूपं प्राप्नोति। वसवो रुद्राः आदित्याः एते सर्वे देवाः इदमेव उपजीवन्ति। यः एवम् उपासनं करोति सोऽपि वसुः रुद्रो वा आदित्यो वा भविष्यति इति लभ्यते। वसूनामेवैको भूत्वा अग्निनैव मुखेन अमृतं दृष्ट्वा तृप्यति। अग्निरूपेण मुखेन इत्यर्थः। तत्किमपि फलमुक्तं तावदेव तत्र द्रष्टव्यम्। उपासनप्रकरणे तृतीयाध्याये अस्ति।
फलं प्रतिपादितम् उपासनायाः। एवं फलं प्रतिपादितम् इत्यादिना वस्वाद्युपजीव्यानि अमृतानि विजानतां वस्वादिमहिमप्राप्तिं दर्शयति। वस्वादिभिः देवैः उपजीव्यानि आदित्यसम्बन्धीनि अमृतानि अमृतशब्दप्रतिपाद्यानि रूपाणि विजानताम् उपासताम् उपासतां किं भवति? वस्वादिमहिमप्राप्तिः। वस्वादिमहिमप्राप्तिर्भवति इति स एव प्रकृते अपेक्षितः विषयः। वस्वादिरूपः यः महिमा तत्प्राप्तिः। एवं खलु वसुभावं प्राप्नोति इति वसु स एव वसुरेव भवति इति सः वसुभावः एव महिमा। एवं वस्वादयस्तु कान् अन्यान् वस्वादीन् अमृतोपजीविनः विजानीयुः। एतदर्थम् इदमुक्तम्। अस्मिन् उपासने वस्वादीनां कथमधिकारो भवति? सः इदानीमेव वसुः वर्तते, अतः अर्थित्वं न भवति। अर्थित्वं न भवति। तस्य वसुत्वप्राप्तिः सिद्धा वर्तते इति कृत्वा सिद्धेनेच्छा इति कृत्वा अस्मिन् उपासने ते अधिकारिणो न भवन्ति फलस्य सिद्धत्वात्। वस्वादेस्तु कान् अन्यान् वस्वादीन् अमृतोपजीविनः विजानीयुः इत्यपि उपासनायाः विषयोऽपि नास्ति। कं वा अन्यं वस्वादिमहिमानं प्रेप्स्येयुः तदपि नास्ति। अन्यं प्रेप्स्येयुः इत्युक्ते अन्यः खलु प्राप्तव्यः। अयमेव स्वयं वसुरस्ति इदानीं। तथा अग्निः पादो वायुः पाद आदित्यः पादो दिशः पादः। अग्निः पादो वायुः पादः आदित्यः पादः दिशः पादः। वायुर्वाव संवर्गः आदित्यो ब्रह्मेत्यादेशः इत्यादिषु देवतात्मोपासनेषु न तेषामेव देवतात्मनाम् अधिकारः सम्भवति। एवं शतशः देवतासम्बन्धीनि उपासनानि उपनिषत्सु वर्तन्ते। तस्य उदाहरणानि दत्तानि। अग्निः पादः वायुः पादः आदित्यः पादः इत्येवम् उपासनम्। एवं वायुर्वाव संवर्गः तत्रापि देवता वायुः। आदित्यो ब्रह्मेत्यादेशः इत्यादिषु देवतात्मोपासनेषु न तेषामेव देवतात्मनाम् अधिकारः सम्भवति। तथा इमामेव भरद्वाजौ अयमेव गौतमः अयं भरद्वाजः इत्यादिष्वप्यऋषिसम्बन्धेषु उपासनेषु न तेषामेव ऋषीणाम् अधिकारः सम्भवति। मध्वादिषु इत्यस्ति। मध्वादिविद्यासु एवं ऋषिसम्बन्धिषु च इमामेव एते ऋषयः गौतमभरद्वाजादयः इमावेव गौतमभरद्वाजौ अयमेव गौतमः अयं भरद्वाजः इत्यादिषु ऋषिसम्बन्धेषु उपासनेषु न तेषामेव ऋषीणाम् अधिकारः सम्भवति तुल्यन्यायेन। एवञ्च औपनिषदासु विद्यासु यदि अधिकारः प्रकल्प्येत देवानाम् अत्रापि स्यात् इति एका आपत्तिः जैमिनिना दीयते। कुतश्च देवादीनाम् अनधिकारः ज्योतिषिभावाच्च यदि तत्रैव सूत्रान्तरं पुनः अनधिकारं समर्थयितुं सूत्रान्तरं पूर्वपक्षसूत्रद्वयं मध्ये यदिदं ज्योतिर्मण्डलं द्युस्थानमहोरात्राभ्यां बभ्रमत् जगदवभासयति तस्मिन् आदित्यादयो देवतावचनाः शब्दाः प्रयुज्यन्ते। वस्तुतस्तु पक्षः उच्यते जैमिनिना। अत्र ज्योतिर्मण्डलमेव आदित्यशब्दस्य अर्थः चेतनो न। यदिदं ज्योतिर्मण्डलं द्विस्थानं द्विलोकः स्थानं यस्य तत् द्विस्थानं किं करोति तत् अहोरात्राभ्यां बभ्रमत् अहोरात्राभ्यां भ्रमति बभ्रमत् जगदवभासयति तस्मिन् आदित्यादयो देवतावचनाः शब्दाः प्रयुज्यन्ते। तादृशे ज्योतिर्मण्डले खलु आदित्यादयः शब्दाः प्रयुज्यन्ते। आदित्यो नाम ज्योतिर्मण्डलविशेषः इत्येव देवतावचनाः शब्दाः प्रयुज्यन्ते। लोकप्रसिद्धेः वाक्यशेषप्रसिद्धेश्च लोकेपि आदित्यो नाम किं कः ज्योतिर्मण्डलम् इत्येव प्रसिद्धिः। वाक्यशेषेपि तथैव अस्ति श्रूयते ज्योतिर्मण्डलस्य लक्षणानि उच्यन्ते। अस्तु तेन किं न च ज्योतिर्मण्डलस्य हृदयादिना विग्रहेण चेतनतया अर्थित्वादिना वा योगः अवगन्तुं शक्यते
मृदादिवत् अचेतनत्वागमात् ते अचेतनपदार्थाः खलु तेषां विग्रहवत्वादिकं नाम कोऽर्थः चेतनश्चेत् तत्र शरीरम् अस्ति वा भोगायतनम् अस्ति वा इति विचारयितुं शक्यते अत्र मृदादिवद् अचेतनानाम् एतेषां हृदयादिविग्रहेण हृदयादिमत्वं शरीरवत्वम् इत्यादिकं कथम् अवगन्तुं शक्यते एतेन अग्न्यादयो व्याख्याताः एवम् अग्न्यादिशब्दानामपि लोकप्रसिद्ध एव आयुः वायुः अग्निः इत्यादयः शब्दाः अपि लोकप्रसिद्धाः अचेतनाः लोकप्रसिद्ध अचेतनार्थकाः एव ग्राह्याः भवन्ति इति वस्तुतस्तु इति जैमिनेः पक्षः तथापि तथा च किं भवति तेषाम् उपासनस्य अत्र प्रसक्तिरेव नास्ति शरीरविग्रहवत्वादिसमर्थनमपि नोपयुज्यते अर्थवादमात्रम् इत्यवगन्तव्यम् तावत्पर्यन्तम् अस्ति वा एवं नाम अचेतनत्वात् स्वभिन्नत्वेन तत्रापि उपास्यत्वं सङ्गच्छते इति देवतया अपि उपासितुं शक्यते न न न का देवता इदानीं देवता एव नास्ति इति देवता वाचकशब्दत्वेन नाम श्रुतौ आदित्यादिशब्दाः ये श्रूयन्ते तेषाम् अचेतनवादित्वम् अस्ति उपासकाः याः देवताः उक्ताः ते वस्तुतः तत्त्वगत्या अचेतनाः एव इति एवम् अचेतना एव अतः देवानाम् अधिकारो नास्ति नाम इदानीम् उपास्याः अपि अचेतनाः एव वा उपास्यानां विषये इदानीं विचारो मास्तु उपासकानां विषये विचारः उच्यते यतोहि उभयत्रापि देवतावाचकशब्दः एव प्रयुज्यते अस्ति उपास्यस्यापि अचेतनत्वमेव भवतु उपास्यम् इत्युक्ते लोके प्रसिद्धाः शब्दाः प्राप्तिः भवति तर्हि उपासने अधिकार एव नास्ति इति प्रथमतः उच्यते अतः उपास्य चिन्ता किमर्थम् एते देवाः इति भवता कीर्तिमानाः पदार्थाः अचेतनाः भोः इति नाम स्तुत्यर्थम् उच्यते इति उच्यते किम् एवं खलु नाम इदानीम् अर्थवादमात्रमिति तर्हि उपास्यानामपि यदि अचेतनत्वं स्यात् तर्हि तद्दृष्ट्वा अन्यैः उपासनं कर्तव्यं खलु तर्हि अचेतनानामेव उपासनं भवति वा उपास्यत्वं चेतनाः उपास्याः इति भवन्ति खलु तर्हि मनुष्याणाम् उपास्याः भवन्ति अचेतनाः एव उपास्याः भवन्तु मनुष्याः खलु इदानीम् उपासकाः अस्तु नाम तर्हि प्राप्तिः अचेतनप्राप्तिः इति भवति खलु फलम् अचेतनप्राप्तिरपि कदाचित् इष्यते मनुष्याणाम् अचेतनप्राप्तिर्नाम अचेतनस्वरूपप्राप्तिः इति न वक्तव्यम् अचेतनसम्बन्धितया तिष्ठति सः सुप्तवत् प्रकृतिलयः इति फलमुच्यते खलु तद्वद् योजनीयम् अग्निः इति कश्चित् अचेतनपदार्थः तत्सम्बन्धी भूत्वा सः चिरं तिष्ठति दुःखं विना तात्कालिकमेव फलम् एवं योजयितुं शक्यते देव अत्र उपासकास्तु कदापि देवाः न भवन्ति कुतः इत्युक्ते आदित्यः अग्निः वायुः एते सर्वे अचेतनपदार्थाः तर्हि देवतात्वम् अस्ति वा इत्युक्ते अस्ति नाम एतावन्मात्रमुच्यते चेदपि अत्र विरोधः परिक्रियते नाम उपासकानाम् अचेतनत्व साधने नैव उपास्याः अपि अचेतनाः इति वक्तव्यमिति नास्ति प्रकृते तावदेव इदानीं ज्योतिषिभावाच्च इति सूत्रस्य तात्पर्यं तावदेव उपासकाः देवाः ये भवता इदानीम् उच्यन्ते देवानाम् अधिकारोऽस्ति न वा इति चिन्तायां तत्र देवतावाचकशब्देन उच्यमानाः पदार्थाः लौकिकं शक्तिग्रहमादाय पश्यामश्चेत् ते चेतना एव भवन्ति इति नियमो नास्ति इति उच्यते चेतनाः एव भवन्ति इति नियमो नास्ति देवता एव देवतावाचकशब्दैः उच्यमानाः देवताः एव देवताः न इति न परन्तु देवताः सर्वापि चेतनाः इति व्याप्तिर्नास्ति यत्र चेतनत्वं भवतु तत्र अस्तु यत्र ज्योतिर्मण्डलादौ शक्ताः शब्दाः भूतादौ शक्ताः शब्दाः अग्न्यादयः शब्दाः प्रयुज्यन्ते देवता परतया तत्रापि तदर्थः चेतनः अपेक्षते इति किमर्थम् अचेतन एव तर्हि दूरनिरस्तं तेषाम् उपासकत्वं अधिकारो नास्ति इत्यत्र विचारः एव तदेव नास्ति एव अधिकारो नास्ति एव इदानीं सामर्थ्यमेव नास्ति
विग्रहवत्वादिसमर्थनेन उपयोगो नास्ति अचेतनस्य स्यादेतत् मन्त्रार्थवादेतिहासपुराणलोकेभ्यः देवादीनां अवगमात् अयम् अदोषः इति न इत्युच्यते। मन्त्रार्थवाद इतिहासपुराणेभ्यः पुराणलोकेभ्यः देवादीनां विग्रहवत्वाद्यवगमात् विग्रहवत्वं चेतनत्वं प्रसादवत्वं पञ्चकमिति विग्रहो हविषां भोगः ऐश्वर्यं च प्रसन्नता इत्युक्तं किल तत् पञ्चकमप्यवगम्यते इति कृत्वा तत् स्वीकर्तव्यं किल। यद्यपि लोके शब्दानां शक्तिः एवं विधा स्यात् अग्निः इत्युक्ते भूते अग्नौ प्रसिद्धिः परन्तु यदा देवतात्वेन रूपेण अग्निः इत्युच्यते अग्निपदार्थः उपस्थाप्यते तदानीम् अग्निदेवतायाः विग्रहवत्वादिकम् अङ्गीकर्तव्यमेव चेतनत्वम् अङ्गीकर्तव्यमेव तृप्तिरङ्गीकर्तव्या एव कथमेतद् अवगम्यते इति चेत् मन्त्रार्थवाद इतिहासपुराणलोकेभ्योऽपि अवगम्यते। मन्त्रार्थवाद इतिहासपुराणलोकेभ्यः देवादीनां विग्रहवत्वाद्यवगमात् अयमदोषः। भवतापि लोके शक्तिग्रहः एवमस्ति इति प्रमाणीकृत्य उक्तं परन्तु लोकेपि लोके चेतनत्वेनापि प्रसिद्धिर्नास्ति वा अस्ति। वायुदेवता इत्युक्ते किञ्चित् चेतनपदार्थः इत्येव लोके प्रसिद्धिः अग्निदेवता इत्युक्ते अयं ज्वलनः इति तथा न ज्वलनसम्बन्धिनी काचन चेतनादेवता इत्येव प्रसिद्धिः। परन्तु वायुशब्दस्य तत्र प्रसिद्धिर्नास्ति लोके। वायुदेवता इति यदा देवतात्वेन यदा वायुशब्दः प्रयुज्यते तदानीमस्ति तदानीं कश्चन चेतनपदार्थः अङ्गीकर्तव्यः इत्येव जनानां भावना भवति तदेव उच्यते। चित्रं कुर्वन्ति इत्यपि उक्तं रत्नप्रभायाम्। अयम् अदोषः इति वदति अयम् अदोषः कः अचेतनपरत्वमेव शब्दानां लोके प्रसिद्धम् इति कृत्वा देवताः अचेतनाः एव भवन्ति तस्मात् तत्र अधिकारचिन्तनं व्यर्थम् इति यदुक्तं तस्य समाधानमुच्यते सः दोषो न। नाम पूर्वोक्तं समाधानवाक्यं खलु नाम सिद्धान्तिनां वाक्यं खलु सिद्धान्तिनां वाक्यमेव स्यादेतत् इति सिद्धान्तिनां वाक्यं न तत् मध्ये पृच्छ्यते परन्तु तदुपरि पूर्वपक्षिणः खण्डनमस्ति किं नेत्युच्यते इतः परं पुनः पूर्वपक्षी वदति मध्ये सिद्धान्तिनां वाक्यं मध्ये सिद्धान्ती वदति मन्त्रार्थवाद इतिहासपुराणलोकेभ्यो देवादीनां विग्रहवत्वाद्यवगमात् अयमदोषः इति। नेत्युच्यते कः दोषः ज्योतिषि प्रसिद्धिः ज्योतिरादौ अचेतने शब्दस्य रूढिरस्ति इत्ययम् अदोषः। अचेतने रूढिरस्ति इत्ययं दोषो। अचेतने रूढिरस्तु तथापि देवतावाचकशब्दानां विषये सा रूढिर्न आदर्तव्या इति नेत्युच्यते। न हि तावल्लोको नाम किञ्चित् स्वतन्त्रं प्रमाणमस्ति प्रत्यक्षादिभ्य एव ह्यवचरितविशेषेभ्यः प्रमाणेभ्यः प्रसिद्ध्यन् अर्थः लोकात् प्रसिद्ध्यति इत्युच्यते। तत्र मया लोकप्रसिद्धिः प्रदर्शिता जैमिनिना भवतापि लोकप्रसिद्धिः प्रदर्शिता इत्युच्यते। वस्तुगत्या आवाभ्याम् उभाभ्यामपि चिन्तनीयं लोको नाम किम् अतिरिक्तं प्रमाणं वा प्रत्यक्षम् अनुमानम् उपमानं लोकः इति अस्ति वा नास्ति। लोको नाम प्रत्यक्षमेव लोकशब्देन प्रत्यक्षं ग्राह्यं तर्हि प्रत्यक्षप्रमाणेन शक्तिग्रहः कथं जायते इत्येव परीक्षणीयं प्रत्यक्षसिद्धाभ्यां सिद्धैः अन्वयव्यतिरेकैः न हि तावल्लोको नाम किञ्चित् स्वतन्त्रं प्रमाणमस्ति प्रत्यक्षादिभ्य एव हि अविचारितविशेषेभ्यः प्रमाणेभ्यः प्रत्यक्षादिभ्यः अत्यन्तपरीक्षां विना प्रत्यक्षादिप्रमाणम् एवमेव यथा प्रतीति प्रत्यक्षादिकं स्वीकृत्य लोकः इति उच्यते। प्रत्यक्षप्रमाणमेव तत् अविचारितविशेषेभ्यः प्रत्यक्षादिभ्यः प्रमाणेभ्यः प्रसिद्ध्यन्नर्थः लोकात् प्रसिद्ध्यति इत्युच्यते। एवं खलु
न चात्र प्रत्यक्षादीनाम् अन्यतमं प्रमाणमस्ति। इदानीं लोकसामान्यव्यवहार उपयोगीनि प्रमाणानि अत्र ग्राह्याणि अन्ततो गत्वा प्रत्यक्षमित्येव इत्येव न लोकव्यवहारोपयोगीनि लौकिकानि प्रमाणानि तैः प्रमाणैः यत् प्रसिद्ध्यति तद् लोके सिद्ध्यति इति उच्यते। अत्र देवतादीनां विग्रहवत्वे विग्रहं हविषां भोगः इत्यादि विग्रहपञ्चकवत्वे किं प्रत्यक्षप्रमाणमस्ति वा? नास्ति। लोके जनाः वदन्ति इत्युक्ते लोके जनाः अपि कथं वदन्ति? इतिहासपुराणादिकं श्रुत्वा वदन्ति, तदेव तेषां प्रसिद्धं। तत्र कथादिषु श्रूयते इति मत्वा वदन्ति, तत्र विचारं कर्तुं ते न प्रभवन्ति। तेषाम् अर्थवादत्वं वा मुख्यार्थतात्पर्यवत्वं वा इत्यादिकं परिशीलयितुम् असमर्थाः जनाः तत् श्रुत्वा एवमेव वदन्ति, तद् विशिष्य प्रमाणं वा न भवति खलु इति। न चात्र प्रत्यक्षादीनाम् अन्यतमं प्रमाणमस्ति। इतिहासपुराणमपि पौरुषेयत्वात् प्रमाणान्तरमूलम् आकाङ्क्षति। प्रमाणान्तरं मूलम् आकाङ्क्षति। अत्र पदच्छेदः नास्ति, प्रमाणान्तरमूलम् आकाङ्क्षति इत्येव पाठः अत्र योजयितुं शक्यते, परन्तु प्रमाणान्तरं मूलम् इत्युच्यते चेत् सम्यक् भवति। प्रमाणान्तरमेव मूलम् अपेक्षते तस्य। पौरुषेयत्वात् किञ्चित् प्रमाणान्तरमूलकत्वम् अपेक्षते। अर्थवादाः अपि विधिना एकवाक्यत्वात् स्तुत्यर्थाः सन्तः न पार्थगर्थ्येन देवादीनां विग्रहादिसद्भावे कारणभावं प्रतिपद्यन्ते। अन्यथा वाक्यभेदो भवति। अर्थवादाः अपि विधिना एकवाक्यत्वात् स्तुत्यर्थाः भवन्ति। एवञ्च स्तुतौ एकं तात्पर्यं, देवतादीनां विग्रहवत्वे च अन्यत् तात्पर्यम् इत्युक्ते किं भवति? वाक्यभेदो भवति। अतः पार्थक्येन देवतादीनां विग्रहादिसद्भावे कारणभावं न प्रतिपद्यन्ते। पार्थक्येन स्वातन्त्र्येण अर्थान्तरे प्रमाणं न भवति। पारतन्त्र्येण तु भवति, कदाचित् अर्थान्तरे प्रमाणं भवति। नाम स्तुतिद्वारभूते अर्थे यद्विना स्तुतिर्नोपपद्यते तदर्थं किञ्चित् उपस्थापनीयं। तत्र विध्युपयोगी किमपि अस्ति चेत् स्वीकर्तुं शक्यते। स्वातन्त्र्येण प्रामाण्यं न भवति। अयञ्च स्वतन्त्रः अर्थः, विधेः अनुपयोगी कश्चन अर्थः, देवताविग्रहवत्वादिकं। तस्मिन् अर्थे प्रामाण्यं भवति इत्युक्ते स्वातन्त्र्येण प्रामाण्यं कल्पनीयं, तथा च वाक्यभेदः स्यात्। परन्तु इदानीं उपनिषद्वाक्येषु उपासना विधीयते, उपासनायाः फलत्वेन अग्निदेवतादिरूपप्राप्तिः उच्यते, तर्हि तत्कर्तुं न्यायेन यत् फलं प्राप्यते तदेव उपास्यम् इति वक्तव्यं। तर्हि चेतनत्वं सिद्ध्यति खलु? चेतनत्वं नाम उपास्यस्य चेतनत्वं सिद्ध्यति। उपास्यस्य चेतनत्वं उपास्यविषये विचारः नास्ति, उपासकविषये एव विचारः। उपास्यविषये विचारो नास्ति, उपासकविषये विचारः इति। अस्तु, नाम इदानीम् अचेतनत्वम् उक्तं खलु, तत्र उच्यते मया। समीचीनम्। उपासकस्यैव उक्तम्। उपास्यस्वरूपं चेतनं भवतु अन्ततो गत्वा, तदानीमपि देवतानाम् अधिकारः अस्ति इति आयाति वा? न आयाति। यतः उपास्या देवता चेतना भवतु, अनेन उपासनफलत्वेन प्राप्यं स्वरूपमपि चेतनं भवतु अपेक्षते चेत् विनापि योजयितुं शक्यते इत्युक्तम्। अस्तु नाम तदपि उपास्यं स्वरूपं चेतनम्, उपासनेन प्राप्यमपि चेतनं स्वरूपं, तत्सर्वं मनुष्येण प्राप्तव्यम्। उपासकस्तु मनुष्य एव, देवः उपासको भवति इत्यत्र किं प्रमाणं वर्तते इति। नाम अचेतनत्वपक्षे तस्य उपासकत्वं तस्य न भवति इत्यत्र ज्योतिषभावाच इति सूत्रेण उक्तं। चेतनत्वपक्षे न भवति इति मध्वादिष्वसम्भवात् इत्यनेन उक्तम्। उभयथा अपि एवं तत्र पार्थगर्थ्येन इत्यस्ति, पृथगर्थतया इत्यर्थः। पृथगर्थः, पार्थगर्थ्यं, पृथगर्थस्य भावः पार्थगर्थ्यम् इति।
अर्थवादाः अपि विधिना एकवाक्यत्वात् स्तुत्यर्थाः सन्तः न पार्थगर्थ्येन देवादीनां विग्रहादिसद्भावे कारणभावं प्रतिपद्यन्ते। मन्त्राः जनतेक्षितः अर्थः यदि मानान्तराविरुद्धः नाम अर्थवादवशात् प्रतीयमानः तस्मिन् अर्थेऽपि अवान्तरतात्पर्यं स्वीक्रियते चेत् कः क्लेशः? कल्पकं नास्ति इत्येव। अवान्तरतात्पर्यं स्वीक्रियते इति उच्यते खलु, स्वीकर्तव्यम् इत्यत्र किं प्रमाणम् इति। एवमेव यथा कथञ्चित् अवान्तरतात्पर्यं न स्वीकर्तुं शक्यते, अवान्तरतात्पर्यग्राहकम् अपेक्षते। अवान्तरतात्पर्यग्राहकं तु विध्यपेक्षा एव, तस्याः अभावे विधिना अनपेक्षितस्तु अर्थः अर्थवादेन मानान्तर अविरुद्धोऽपि न स्वीकर्तुं शक्यते, तात्पर्यग्राहकाभावात् इत्येव। अस्माकं मतेपि तथैव वा? मीमांसकानाम् एवमेव मीमांसकमतेपि तथैव, इदानीं वेदान्तिनामपि वक्ष्यमाणं मतेपि तथैव। अतः विधेः अपेक्षा वर्तते इति समर्थनमेव कर्तव्यम्। देवतानां विग्रहवत्वे विध्यपेक्षा अस्ति इति समर्थ्यते चेत् इदं सर्वं सुस्थं भवति। मन्त्राः अपि श्रुत्यादिविनियुक्ताः प्रयोगसमवायिनः अभिधानार्थं न कस्यचित् अर्थस्य प्रमाणमित्याह। अभिधानार्थाः इति अस्ति अत्र पाठः। अभिधानार्थाः इत्येव न कस्यचित् अर्थस्य प्रमाणमित्याचक्षते। मन्त्रोऽपि न प्रमाणं। मन्त्राः श्रुत्यादिविनियुक्ताः, श्रुत्यादिश्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यारूपैः प्रमाणैः अन्यतमेन प्रमाणेन विनियुक्ताः मन्त्राः। कर्मसु विनियुक्ताः मन्त्राः दृष्टार्थं वा अदृष्टार्थं वा विनियुक्ताः प्रयोगसमवायिनः, प्रयोगसम्बद्धाः अभिधानार्थाः, प्रयोगसम्बन्धी अर्थस्मारकाः बोधकाः। न कस्यचित् अर्थस्य प्रमाणं, कस्मिंश्चित् अर्थे प्रमाणभूताः न भवन्ति मन्त्राः। यतोहि स्मारकाः खलु, स्मृतिश्च न प्रमाणं। स्मृतिः प्रमाणम् अस्ति। एवञ्च स्मृतिजनकानां प्रमाणत्वव्यवहारो नेष्यते इत्येव। अतः मन्त्राः अपि प्रमाणभूताः न भवन्ति। मन्त्राणां व्यर्थता इति न, प्रमाणत्वेन रूपेण उपयोगो न क्रियते इति स्थिते प्रयोजनमस्ति। स्वाध्यायविधिपरिगृहीतानां सर्वेषां प्रयोजनवत्वनियम एव। प्रयोजनवदर्थपर्यवसायित्वं वक्तव्यम् इत्येव नियमः। साधनीभूतस्वाध्यायः। प्रयोजनं नाम तत्र तत्त्वनिश्चय एव प्रयोजनमिति न, अनेकानि प्रयोजनानि भवन्ति। मन्त्राणां प्रयोजनमस्ति, प्रयोजनवान् अर्थोऽपि अस्ति। कर्माङ्गत्वेनैव तद्लभ्यते। एवं तस्मादभावः देवादीनाम् अधिकारस्य। पुनः पूर्वपक्षः प्राप्तः। अन्ते अन्तिमं अभिधानार्थाः इत्यस्य अभिधानक्रिया, अभिधानमिति क्रिया प्रयोगसम्बन्धी अर्थस्य अभिधानं कथनं। अभिधानम् इत्यस्य कथनम् इत्यस्य शब्दः इति न स्यात्। शब्दः इति न अभिधानक्रिया बोधनम् इत्यर्थः, स्मारणम् इत्यर्थः प्रकृते। प्रयोगसमवेतार्थस्मारकाः इत्येव अन्ततो गत्वा प्रयोगसमवायिनः अभिधानार्थाः, प्रयोगसम्बन्धिनः अर्थस्य स्मारणार्थाः। प्रयोगसमवेतार्थस्मृतिप्रयोजनकाः। तस्मादभावः देवादीनाम् अधिकारस्य अभावः एव। कुतः इत्युक्ते विग्रहवत्वाद्यभावेन सामर्थ्याभावात् एवं। तस्मात् मन्त्र इतिहासपुराणादीनाम् अर्थवाद प्रायत्वात् प्रमाणत्वाभावात्। अन्तिमं सिद्धान्तसूत्रं भावन्तु बादरायणोऽस्तिः। भावन्तु बादरायणः अस्तिः इति अंशद्वयम्। तुशब्दः पूर्वपक्षं व्यावर्तयति। बादरायणस्त्वाचार्यः भावम् अधिकारस्य देवादीनामपि मन्यते। देवादीनामपि अधिकारस्य भावं मन्यते, न तु अभावम्। यद्यपि मध्वादिविद्यासु देवतादिव्यामिश्रासु असम्भवः अधिकारस्य, तथाप्यस्ति हि शुद्धायां ब्रह्मविद्यायां सम्भवः।
क्वचित् नास्ति इति कृत्वा अन्यत्रापि नास्ति इति कथं भवता उच्यते? तत् साजात्येन यदि ब्रह्मविद्यायाम् अधिकारः स्यात् तत् साजात्येन मधुविद्यायामपि अधिकारः वक्तव्यः आपतेत्, तच्च वक्तुं न शक्यते इति न्यायः असमीचीनः इति। क्वचित् अस्ति इति कृत्वा अन्यत्रापि अस्ति इत्यपि न आयाति, क्वचित् नास्ति इति कृत्वा अन्यत्र नास्ति इत्यपि न आयाति। यथा निषादस्थपतिं याजयेदिति तत्र निषादस्य अधिकारः न तु अन्यत्र। एवम् अन्यत् तत्र एकस्याम् इष्टौ अधिकारः वर्तते, तर्हि ज्योतिष्टोमेप्यस्तु इति नास्ति, क्वचित् अस्ति क्वचित् नास्ति। अर्थित्वाद्यनुसारेण निर्णेतव्यम्। अर्थित्वं विध्यनुसारेण निर्णेतव्यं, विध्यनुसारेण निर्णेतव्यम्। अत्र तु विशिष्य अधिकारित्वबोधकः विध्यनुसारेण इत्येव संक्षिप्य वक्तव्यं। विधिः कथं प्रवर्तते इत्युक्ते एतत् सर्वम् आदाय प्रवर्तते। यद्यपि मध्वादिविद्यासु देवतादिव्यामिश्रा स्वसम्भवः अधिकारस्य देवतादिव्यामिश्रासु इति देवतादिसम्बन्धिषु असम्भवः अधिकारस्य तथाप्यस्ति अस्ति हि शुद्धायां ब्रह्मविद्यायां सम्भवः। शुद्धायां मोक्षकारणीभूतायां ब्रह्मविद्यायां खलु अन्ततो गत्वा अत्र अधिकारचर्चा आरब्धा, तत्र तु सम्भवः अस्ति एव। शुद्धायाम् इत्युक्ते देवतादिव्यामिश्रा न सम्बद्धा, देवतासम्बन्धिनी इयं विद्या नास्ति, देवताप्राप्तिफलिकापि नास्ति, तर्हि तत्र अधिकारः सम्भवति। सम्भवः सामर्थ्य अर्थित्वसामर्थ्याप्रतिषेधाद्यपेक्षत्वादधिकारस्य अधिकारस्य अर्थित्वं सामर्थ्यम् अप्रतिषेधश्च अपेक्षते। अर्थित्वम् अपेक्षते, सामर्थ्यम् अप्रतिषेधः अपर्युदस्तत्वम् इति, एतत्त्रयम् अस्ति देवानाम्। अधिकारस्य इति प्रतिज्ञा। अर्थित्वं भावि दुःखालोचननिमित्तं भवति, सामर्थ्यं शरीरवत्वा वक्ष्यमाणरीत्या शरीरवत्वेन भवति, अपर्युदस्तत्वम् अस्ति एव। न च क्वचिदसम्भवः इत्येतावता यत्र सम्भवस्तत्राप्यधिकारोपपद्येत। अधिकारः अपोद्येत, क्वचित् न सम्भवति इत्येतावता अन्यत्रापि न सम्भवति अधिकारः इति न वक्तव्यम्। मनुष्याणामपि न सर्वेषां ब्राह्मणादीनां सर्वेषु राजसूयादिषु अधिकारः सम्भवति। मनुष्याणामपि न सर्वेषाम् इत्युक्ते ब्राह्मणादीनां सर्वेषु अधिकारो नास्ति, राजसूये ब्राह्मणस्य अधिकारो नास्ति। एवञ्च वैदिकाः उपायाः वर्णाश्रमादि प्रविभागानुसारेण प्रविभक्ताः वर्तन्ते, सर्वस्यापि श्रेयोपायः अस्ति, नास्ति इति न। वैलक्षण्यं तु अवगन्तव्यम्। अस्य अयं श्रेयोपायः इत्युक्ते ममापि तदस्तु इति कथनस्य को अभिप्रायः? तव अन्यत् श्रेयोपायः अस्ति, यदि श्रेयसः उपायः एव नास्ति चेत् प्रष्टव्यं कस्यचित्, तथा नास्ति। तत्र अन्यस्य कृते श्रेयोपायः यः निर्दिष्टः तदेव मम अस्तु इति कोऽयं वादः इत्येव। क्वचित् न सम्भवति इति तावता सर्वत्र न सम्भवति इति। एवं तत्र न सम्भवति चेत् मास्तु, स्वस्य यः उपायः सः स्वीकर्तव्यः। क्वचित् सम्भवति तावता सर्वत्रापि सम्भवति इत्यपि न। मनुष्याणामपि न सर्वेषां ब्राह्मणादीनां सर्वेषु राजसूयादिषु अधिकारः सम्भवति। सर्वेषां ब्राह्मणादीनाम् इति पठ्यते चेत् कः क्लेशः? केषाञ्चित् ब्राह्मणानां राजसूये अधिकारः इति तथा नास्ति, मनुष्याणामपि सर्वेषाम् इति तत्र योजनीयं। तत्र यो न्यायः सः अत्रापि भविष्यति। सर्वेषाम् इत्यस्य व्याख्यानं ब्राह्मणादि। एवमेवं तथा तत्र यो न्यायः सः अत्रापि भविष्यति। अत्रापि भविष्यति इत्युक्ते मधुविद्यायाम् आदित्यस्य अधिकारो नास्ति। आदित्यदेवतायाः आदित्यकर्मिकायां मधुविद्यायाम् आदित्योपासनं तत् इति कृत्वा आदित्यदेवतायाः तत्र अधिकारो नास्ति। अन्यस्मिन् उपासने अधिकारो भवतु, ब्रह्मविद्यायामपि अधिकारो भवतु। तत्र सामर्थ्याभावोपि वक्तुं शक्यते वा? यतोहि इत्युक्ते स्वाभे आदित्योपासनम् इत्युक्ते स्वस्यैव चिन्तनं कर्तव्यं। तत् शक्यते, तद् औपाधिकभेदमादाय चिन्तने क्लेशो नास्ति। कल्पान्तरमपि न अपेक्षते, स्वस्यैव कल्पान्तरस्थम् आदित्यं वा उपासीत, स्वस्यैव रूपभेदेन उपास्यत्वम् उपासकत्वं सम्भवति। उपासनावृत्तिः खलु।
अहङ्ग्रहोपासनम् अहङ्ग्रहोपासनमस्ति तस्यैव ब्रह्मत्वेन रूपेण उपास्यत्वं जीवत्वेन उपासकत्वम् अहङ्ग्रहोपासनेषु आदित्यो ब्रह्म इति उपासने अहङ्ग्रहोपासना कर्तव्या अहं ब्रह्म इति अन्ततो गत्वा उपासना आदित्यो ब्रह्मेति अहङ्ग्रहोपासनं नास्ति न यदि देवतादृष्ट्या उच्यते तर्हि देवतया अहङ्ग्रहोपासना आदित्यो ब्रह्म इति प्रतीकोपासनमेव तत्र आदित्यस्य अधिकारः कल्पनीयश्चेत् चिन्तनं खलु किञ्चित् औपाधिकं भेदमादाय चिन्तयितुं शक्यते अतः सामर्थ्यं वारयितुं तद्वशात् सामर्थ्यं नास्ति इति न वक्तव्यं शरीराभावात् अचेतनत्वात् आदित्यः नाम स्वयं अचेतनपदार्थः इत्युक्ते सामर्थ्यं न भवति तस्य परिहारो वक्तव्यः ब्रह्मविद्यां तत्र यो न्यायः सः अत्रापि भविष्यति ब्रह्मविद्यां च प्रकृत्य भवति दर्शनं श्रौतं देवाद्यधिकारस्य सूचकं तद्यो यो देवानां प्रत्यबुध्यत स एव तदभवत् तद्यथ ऋषीणां तथा मनुष्याणां यथा ऋषीणां मध्ये यः ऋषिः आत्मस्वरूपं प्रत्यबुध्यत अथवा ब्रह्मस्वरूपं प्रत्यबुध्यत सः तदभवत् ब्रह्मविद् ब्रह्मैव भवति ब्रह्मवेद ब्रह्मैव भवति इति न्यायेन यो यो देवानां प्रत्यबुध्यत इत्यस्ति देवानां मध्ये यः प्रतिबोधं प्राप्तवान् ब्रह्मसाक्षात्कारं प्राप्तवान् स एव तदभवत् सः तदभवदेव इति अन्वयः इत्येवं देवानामपि तत्र ब्रह्मसाक्षात्कारादिकं तदुपायानुष्ठानादिकं ज्ञायते इति ते होचुर्हन्त तमात्मानमन्विच्छामः यमात्मानमन्विष्य सर्वांश्च लोकानाप्नोति सर्वांश्च कामानिति इन्द्रो ह वै देवानाम् अभिप्रवव्राज विरोचनः असुराणाम् देवानां मध्ये इन्द्रः प्रवव्राज प्रव्रज्यं स्वीकृतवान् इत्यपि अस्ति असुराणां मध्ये विरोचनः इत्यादि च अत्र आश्रमसन्यासः नोच्यते खलु आश्रमसन्यासो न विद्वत्सन्यासः आश्रमसन्यासो न विद्वत्सन्यासः आश्रमसन्यासः इति वर्णाश्रमप्रविभागस्तु मनुष्याणां मध्ये एव अतः तद्वत् किञ्चित् कृतवान् इति तत्स्थानीयं तत्स्थानीयचर्यां स्वीकृतवान् इति योजनीयं तावदेव नाम शमादिकं एवं तथाविधां स्थितिं स्वीकृतवान् इत्येव एवञ्च उपायानुष्ठानं फलप्राप्तिश्च अत्र उच्यमाना अस्ति देवानामपि विविदिषासन्यासः इत्युक्ते आश्रमसन्यासः एव खलु न विविदिषासन्यासः विद्वत्सन्यासः इत्यादि सर्वम् आश्रम अत्र वर्णाश्रम प्रविभागपूर्वकं मनुष्येषु एव देवेषु तथा विभागादिकं नास्ति अतः सन्यासं प्रवव्राज इत्युक्तेपि अत्र यथा सन्यासः तथा न चिन्तनीयं तद्रीत्या किञ्चित् तत्स्थानापन्नं यदर्थं सन्यासः तां चर्यां स्वीकृतवान् प्रकृते तदेव अपेक्षते एवम् अत्र यथा सन्यासः तद्वत् सन्यासः अस्ति वा अत्र यथा वेदाध्ययनं तथा वेदाध्ययनमस्ति वा इत्येतत् सर्वं नापेक्षते तत्फलकं किञ्चित् तत्र देवानाम् अनुष्ठाने एतन्नियमजन्यम् अदृष्टं तस्य नापेक्षते अदृष्टं नापेक्षते दृष्टप्रयोजनमेव अपेक्षते दृष्टप्रयोजनमेव अपेक्षते इत्यादीनि च इत्यादि च स्मार्तमपि गन्धर्वयाज्ञवल्क्यसंवादादि स्मार्तमपि लिङ्गम् अस्ति इदं सर्वं देवानाम् अधिकारो वर्तते इत्यत्र लिङ्गम् लिङ्गम् इति कुतः उच्यते श्रुतिः इति वक्तुं शक्यते खलु श्रुतेरनुपापकं यो यो देवानां प्रत्यबुध्यत स एव तदभवत् इति देवानाम् अधिकारो वर्तते इत्यत्र श्रुतिः इति न वक्तव्यं वा लिङ्गमिति कुत्र अस्ति मया उक्तं तावदेव ब्रह्मविद्यां च प्रकृत्य भवति दर्शनं श्रौतं दर्शनं भवति इति लिङ्गमेव इदम् उच्यते
अधिकारित्वे लिङ्गं सूचकम् यतः अधिकारित्वे श्रुतिः इत्युक्ते देवानाम् अधिकारो वर्तते इति साक्षात् न इति साक्षात् कथनमेव श्रुतिः इदं वाक्यं तद् देवानाम् अधिकारं प्रतिपादयितुम् आगतं वाक्यं नास्ति एवञ्च अन्यार्थेन वाक्येन अन्यार्थकस्यापि वाक्यस्य अन्यार्थकादपि वाक्यात् स्वापेक्षितार्थः यदा गृह्यते तदानीं तस्य वाक्यस्य लिङ्गविधया एव उपयोगः एतद् वाक्यं देवानाम् अधिकारं प्रतिपादयिष्यामि इति आगता श्रुतिर्न इयम् अन्यार्थं तत्र उक्तं तेन अस्माकम् अपेक्षितांशः ज्ञायते इत्येवं रूपेण यदा श्रुतिवाक्यस्य उपयोगः क्रियते तदा श्रुतिरिति न वक्तव्यं लिङ्गम् इति वक्तव्यम् अन्यार्थम् इत्युक्ते मुख्यं तात्पर्यम् अन्य वर्तते अन्यत्र वर्तते मुख्यं वा अवान्तरं वा तात्पर्यम् एवम् अन्यत्रैव अस्ति अन्यार्थं स्वापेक्षितांशः अस्माभिः ततः गृह्यते तदा लिङ्गमित्येव यदप्युक्तं ज्योतिषिभावाच्चैति अत्र ब्रूमः इदानीम् एतेषां वाक्यानाम् अर्थवादत्वमेव अस्तु इति पूर्वपक्षयुक्तरीत्या अस्तु ज्योतिषिभावाच्च इत्यादिना तत्र अचेतनत्वं च उक्तं देवानां देवतावाचकशब्दानाम् अचेतनार्थकत्वम् उक्तम् इति अग्रे प्रश्नो उक्तं किल पूर्वमेव उक्तं तस्य समाधानं वक्तव्यम् यदप्युक्तं ज्योतिषिभावाच्चेति अत्र ब्रूमः ज्योतिरादिविषया अपि आदित्यादयः देवतावचनाः शब्दाश्चेतनावन्तम् ऐश्वर्याद्युपेतं तं तं देवतात्मानं समर्पयन्ति मन्त्रार्थवादादिषु तथा व्यवहाराः ज्योतिरादिविषयाः अपि आदित्यादयः देवतावचनाः शब्दाः चेतनावन्तम् ऐश्वर्याद्युपेतं तं तं देवतात्मानं समर्पयन्ति चेतनमेव चेतनावान् इत्युक्ते चेतनः चेतनमेव देवतात्मानं समर्पयन्ति मन्त्रार्थवादादिषु तथा व्यवहारः मन्त्रार्थवादादिषु चेतनोचितव्यवहारवत्यः देवताः कीर्त्यन्ते आदिपदेन अत्र इतिहासपुराणादिकं गृह्यते अस्ति ह्यैश्वर्ययोगात् देवतानां ज्योतिराद्यात्मभिश्च अवस्थातुं यथेष्टं च तं तं विग्रहं ग्रहीतुं च सामर्थ्यम् ऐश्वर्ययोगादेव इदं सामर्थ्यम् उपपादनीयं देवतानाम् ऐश्वर्ययोगः अस्ति अतः ज्योतिराद्यात्मभिश्च अवस्थातुं ज्योतिराद्यात्मनापि ते शरीरं स्वीकृत्य अवतिष्ठन्ते यथेष्टं तं तं विग्रहं गृहीतुं सामर्थ्यमस्ति शरीरं स्वीकर्तुं सामर्थ्यमस्ति तत्कथं ज्ञायते तथा हि श्रूयते सुब्रह्मण्यार्थवादे मेधातिथिर्मेषेति मेधातिथिं काण्वायनम् इन्द्रो मेषो भूत्वा जहार इति सुब्रह्मण्यार्थवाद नाम सुब्रह्मण्याह्वानमिति सोमयागे सुब्रह्मण्यः इति उद्गात्रगणे विद्यमानः ऋत्विक् तस्य तावदेव कार्यं बहु कार्यं नास्ति स्तोत्रेषु तस्य प्रवेशो नास्ति सुब्रह्मण्याह्वानमित्यस्ति उच्चैः इदं वक्तव्यं तत्र इन्द्रस्य किञ्चित् स्तुतिः वर्तते तत्र एतत् सर्वम् अन्तर्गतं शृणुमः मेधातिथिर्मेषेति मेधातिथिं काण्वायनम् इन्द्रो मेषो भूत्वा जहार इति इन्द्रः मेषो भूत्वा जहार इत्यादि इन्द्रस्य अपदानानि तत्र कीर्त्यन्ते इन्द्रस्य के विशेषाः इन्द्र एव तत्र सुब्रह्मण्यः इत्युक्ते इन्द्रः तस्य आह्वानं क्रियते तत्र इन्द्रस्य के महिमानः सन्ति इति तत्र अहल्यायै जारा इत्यपि अस्ति इन्द्रस्य अनेके विशेषाः तत्र श्रूयन्ते तत्र इदमपि मेषो भूत्वा जहार इत्यस्ति प्रकृते किमर्थम् उच्यते इत्युक्ते अनेकशरीरग्रहणे सामर्थ्यमस्ति इत्यत्र तात्पर्यं प्रतीयते तस्मात् वाक्यात् सुब्रह्मण्यशब्दस्य कथम् इन्द्रपरत्वं सुब्रह्मण्यः इति ऋत्विजः नाम एव सुब्रह्मण्याह्वानम् इति सुब्रह्मण्यकर्तृकम् आह्वानम् इत्यपि वक्तुं शक्यते सुब्रह्मण्यकर्मकम् आह्वानम् इत्यपि वक्तुं शक्यते सुब्रह्मण्यः इत्यस्य कर्मपरत्वे
ततः सुब्रह्मण्य इति तत् किं सम्बोधनं यदि अस्ति गाने सुब्रह्मण्यो ओं सुब्रह्मण्यो ओं इति अस्ति इन्द्र आगच्छ सुब्रह्मण्यः इति यौगिकव्युत्पत्त्या सुब्रह्मण्यः तत्र सुष्ठु ब्रह्मण्यं यस्य सुब्रह्मण्यः विष्णुपरतया अपि अस्ति सुब्रह्मण्यशब्दः सुब्रह्मण्य इति विष्णोः सम्बोधनमस्ति अतः इदानीं लोके सुब्रह्मण्यः इति कश्चित् अन्यः देवताविशेषः उच्यते इति कृत्वा तथा वैदिकी रूढिः इति नापेक्षते स्मर्यते च आदित्यः पुरुषो भूत्वा कुन्तीम् उपजगामः इति मृदा इत्यादि स्मर्यते एतेन अनेकविग्रहवत्वं ज्ञायते मृदादिष्वपि चेतना अधिष्ठातारः अभ्युपगम्यन्ते मृदब्रवीत् अपोब्रुवन् इत्यादि दर्शनात् इत्यादौ अधिष्ठातृदेवताः अपि वर्तन्ते एवञ्च चेतनोचितव्यवहाराः यदा यत्र अचेतनस्य श्रूयते तत्र सतिसम्भवे अभिमानिदेवतापरत्वं वक्तुं शक्यते तद्दृष्ट्वा वक्तव्यं सर्वत्र न वक्तव्यम् अभिमानिदेवता इति वर्तते अभिमानिदेवता अत्र कः विशेषः अभिमानिदेवता अपि तेनैव शब्देन व्यपदिश्यते मृद् अभिमानिनी देवता अपि मृत् शब्देन उच्यते इति वस्तुगत्या उभयथा अपि अतः मृत् शब्दस्य लोके अचेतनपरत्वम् अस्ति इति कृत्वा मृदब्रवीत् इत्यत्रापि अचेतनपरत्वम् इति न वक्तव्यम् उभयथापि वस्तुगत्या तत्र जघन्यवृत्तिकल्पना कर्तव्या क्रियताम् अपेक्षते मृदब्रवीत् इतर मृदिलक्षणा कर्तव्या सिद्धान्तिमते अब्रवीत् इति शब्दस्य गौणत्वं स्वीकरणीयं पूर्वपक्षमते अचेतनत्वस्वीकारे तर्हि अतः किं विनिगमकमिति तात्पर्यग्राहकमस्ति खलु तत्र अभिमानिदेवता तत्र प्रविष्टा वर्तते इत्यादिषु तत् प्रकरणं दृष्ट्वा तात्पर्यग्राहकमस्ति चेत् तथा वक्तव्यं लक्षणायां ज्योतिरादेस्तु भूधातोः आदित्यादिषु अचेतनत्वम् अभ्युपगम्यते तत्र किम् अभिमानिदेवता व्यपदेशः इति जागरूकतया वक्तव्यमिति किमर्थम् उक्तं तत्तेजो ऐक्षता इत्यत्र न वक्तव्यं तत्तेजो ऐक्षता इत्यत्र त आप ऐक्षन्त इत्यत्र अभिमानिदेवता व्यपदेशः इति नोच्यते उच्यते वा किमर्थं न सदा ऐक्षता इत्येव उच्यते न तदवच्छिन्न चैतन्यम् ऐक्षता इति इत्येव तेजोवच्छिन्नः सत्पदार्थः ऐक्षता इत्येव लक्षणया तत्र अभिमानिव्यपदेशो नास्ति किमर्थं नास्ति इत्युक्ते पञ्चीकरणात् पूर्वतनस्थितिः खलु इयं देवतानां शरीरादिकं न निष्पन्नं तत्रैव उक्तम् अभिमानिदेवता इति न यतः अभिमानिदेवता इति वक्तव्यं चेत् देवतादीनाम् उपाधिः तस्मिन् काले अस्ति वा नास्ति सृष्टेः आद्यावस्थायां वर्तते तस्मात् चेतनव्यवहारः भवतु चेतनस्तु अभिमानिदेवतात्मकः एव अपेक्षते इति नास्ति खलु साक्षात् परमात्मा वर्तते चेतनः स एव तत्र अभिधीयते इति वक्तव्यं कुत्रचित्तु एवम् अन्यत्र बहुत्र अभिमानिव्यपदेशे एव परन्तु यः कोऽपि पदार्थः यदा गृह्यते इदानीं घटः उक्तवान् इत्यस्ति मन्यताम् घटाभिमानिनी देवता इति नास्ति अभिमानिदेवता इत्युक्ते तत्र अभिमानिदेवता सर्वत्र प्रविष्टा घटेपि प्रविष्टा घटे नास्ति इति न घटनियामिका देवता अस्ति परन्तु घटत्वेन घटनियामिका न मृत्वेन इत्येव पृथिव्यभिमानिदेवता इति वर्तते अपाम् अभिमानिदेवता इति वर्तते तावदेव तत्र घटत्वेन रूपेण घटस्य काचन अभिमानिदेवता इति नास्ति तथा अवगन्तव्यम् एवं च यत्र सृष्ट्यनन्तरकालीनः पदार्थः प्रतिपाद्यते तत्र तु अब्रवीत् इत्यस्य मुख्यत्वं स्वीकर्तुं शक्यते देवता मृच्छब्दस्य देवतापरत्वमादाय बाधकं नास्ति इति तावदेव तथैव स्वीकर्तव्यम् इत्यत्र सत्याम् अपेक्षायां स्वीकर्तुं शक्यते कुत्रचित् पञ्चतन्त्रकथादिषु व्यवहारोऽप्यस्ति तत्र केवलम् अर्थवादः इत्येव वक्तव्यं पञ्चतन्त्रकथादिष्विव काकः उक्तवान् शृगालं प्रति उक्तवान् इत्युच्यते खलु तत्र काकानां तस्मिन् काले सामर्थ्यमासीत् इति कल्पनं नावश्यकं काकानां भाषणसामर्थ्यमासीत्
इति तु एवम् अनावश्यकं कल्पनं न नेष्यते। परन्तु इदानीमपि विनिगमकं नागतं खलु, कुत्र का जघन्यवृत्तिकल्पना कर्तव्या इत्यत्र तत्र सृष्टेरनन्तरं विद्यमानः कालः प्रतिपाद्यते, तावता देवतापरत्वम् अबाधितं तावत् देवतापरत्वम् अभिमानिदेवतायाः वाक्यमिदम् इत्यत्र तात्पर्यग्राहकमस्ति चेत् तत्र अभिमानिदेवतापरतया लक्षणा कर्तव्या। मृदब्रवीत् इत्यत्र तावदेव। किं तात्पर्यग्राहकं वर्तते? अस्ति तत्र प्रकरणे भवति खलु, प्रकरणबाधो नास्ति तावदेव। बाधो नास्ति इति न, देवता प्रविष्टा इत्युक्त्वा अनन्तरं मृदब्रवीत् इत्युच्यते चेत् अग्निर्मुखं वाग्भूत्वा मुखं प्राविशत् सः एवम् उक्तवान् इत्युक्ते अभिमानिदेवता एव। घटत्वेन घटनियामिका अभिमानी देवता काचित् नास्ति इत्युक्तम्। कुतः तथा? अश्रवणादेव अश्रवणादेव घटाभिमानी देवता इति न श्रूयते, मृदभिमानी देवता इति अस्ति। कुत्रचित् घटः ब्रवीत् इति अस्ति चेत् तथा कल्पयितुं शक्यते वा? तत्र देवता प्रकरणं स्यात् तदा एव कल्पयितुं शक्यते। केवलं कथारूपेण उच्यते चेत् न कल्पयितुं शक्यते। अनन्यथा सिद्धं लिङ्गम् अपेक्षते तावदेव। देवतैव इयं देवताप्रतिपादनमेव इदम् इत्यत्र लिङ्गं तत्रैव अपेक्षते, तदा कल्पयितुं शक्यते। यदा देवतापरत्वं न स्वीक्रियेत तर्हि बहूनां गौणत्वं कल्पनीयं स्यात्। तर्हि तादृशावस्थायाम् अनन्यथा सिद्धं लिङ्गं वर्तते, तस्मात् देवतापरत्वं स्वीक्रियते तावदेव। तत्र जागरूकतया एव वक्तव्यं, यतः पुराणेषु वा उपनिषत्सु वा वेदेपि सर्वत्र वेदेतिहासपुराणेषु केवलकाल्पनिकव्यवहारोऽपि अस्ति। केवलकाल्पनिकव्यवहारोऽपि बहुलं श्रूयते। अब्रवीत् इति चेतनव्यवहारः, चेतनसदृशः अचेतनव्यवहारः अस्ति। सर्वत्र अभिमानिदेवता इति वा इत्यादि तदेव किञ्चित् कस्यचित् भोगायतनम् आसीत् इत्यादि कल्पनं नावश्यकम्। कुत्रचित् कथा सन्दर्भः सः इति कथा मध्यपतितत्वेन त्यज्यते इत्येव। मैनाकपर्वतः हनुमन्तम् उक्तवान् इत्युक्ते मैनाकपर्वताभिमानिनी देवता इति एतादृशं कल्पनम् असहृदयत्वमेव गमयति। तथा नापेक्षते। कथा खलु। तत्र वर्णनं भोः, तथा हनुमतः कश्चन प्रबोधो जातः इति तत्र पर्वतः उक्तवान् इति भवेत्। पुराणे सर्वं कल्पयितुं तथा यथावत् औचित्येन युक्तियुक्तं कल्पयितुं न शक्यते। कथा इत्येव अवगन्तव्यं। बहूनां शब्दानां गौणत्वं स्वीकरणीयं स्यात्, तर्हि बहूनां कल्पनीय स्वीकर्तव्यं स्यात्। किमर्थं? तत्र सम्भाषणमध्यपतितानां सर्वेषामपि गौणत्वम् इति स्यात्। अस्तु, कथा खलु, कथायाम् इष्यते एव गौणत्वं। काव्ये बहुत्र व्यञ्जनावृत्तिराश्रयणीया स्यात् इत्युक्ते इष्टापत्तिः। काव्ये प्रतिपदं व्यञ्जनावृत्तिराश्रयणीया इत्युक्ते वैयञ्जनिकमेव तत्पदं प्रयुक्तमस्ति कविना। माहात्म्यं तत्। प्रतिशब्दं व्यञ्जना अस्ति इति काव्ये दोषो वा? तद्वदेव इदं माहात्म्यं खलु तत्। प्रतिशब्दं व्यञ्जना वर्तते इत्युक्ते कवेः माहात्म्यं तत्। परन्तु केवलं सहृदयास्वादार्थं पुराणरचना नास्ति खलु। सहृदयास्वादार्थमित्येव नापेक्षते, तत्त्वस्य सरसं बोधनाय इति वर्तते। सरसं बोधनम् इति सरसरूपेण तत्त्वबोधनमपि, तत्त्वबोधनपर्यवसायित्वं काव्यस्यापि अस्ति। तत् सरसया शैल्या यदा बोध्यते तदा तथैव वाक्यप्रयोगो भवति लोके। तत्र अग्रे पठतु। मठेनापि उक्तं खलु कान्तासंहिता इति। एवं कान्तासंहितया उपदेशयुजे इत्यस्ति। ज्योतिरादेस्तु भूधातोरादित्यादिष्वचेतनत्वम् अभ्युपगम्यते। चेतनास्त्वधिष्ठातारः देवतात्मानः मन्त्रार्थवादादिषु व्यवहारादित्युक्तम्। चेतनास्तु अधिष्ठातारः देवतात्मानः मन्त्रार्थवादादिषु। ज्योतिरादेस्तु भूधातोः इति कः? ज्योतिरादेस्तु
भूतधातोः भूधातोः न भूतधातोः भूतपदार्थः एवं द्विधा भवति। भूतधातोः आदित्यादिषु अचेतनत्वम् अभ्युपगम्यते इत्युक्ते ज्योतिरादेस्तु भूतधातोः आदित्यादिषु अचेतनत्वम् अभ्युपगम्यते चेतनास्तु अधिष्ठातारः देवतात्मानः मन्त्रार्थवादादिषु चेतनास्तु अधिष्ठातारः भवन्ति इति मण्डलं तु अचेतनमेव ज्योतिर्मण्डलम् अचेतनमेव भवतु तस्य अधिष्ठातारः देवतात्मानः वर्तन्ते आदित्याभिमानिनी देवता श्रुतौ श्रुता खलु अस्ति तस्मात् तत्र सा स्वीकर्तुं शक्यते इति स्वीकृतम् एवं भूतधातुः इति शब्दस्य कः अर्थः? भूतधातुः नाम भूतपदार्थः इत्यर्थः भौतिकम् इत्यर्थः भौतिकं वस्तु आदित्यादिषु अचेतनत्वम् अभ्युपगम्यते चेतनास्तु अधिष्ठातारः देवतात्मानः मन्त्रार्थवादादिषु व्यवहाराः तत्रापि तेजोधातुः इत्युक्तं खलु एवं अनुकृतेस्तस्य च इत्यधिकरणे तेजोधातुः इति शब्दप्रयोगः तेजोविकारः इत्यर्थः अतः मन्त्रार्थवादादिषु व्यवहारात् तत्र चेतनाः अधिष्ठातारः सन्ति ज्योतिरादेस्तु अचेतनत्वमेव यदप्युक्तं मन्त्रार्थवाद किञ्चित् विरम्यव्यापारः